श्रीहनुमानिष्टस्तोत्र ततः स तुलसीदास सस्मारघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीर सीतालक्ष्मणसयुता किं करिष्यत्ययुं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबल महालाङ्गुलनिक्षष्पैर्निहता किल राक्षसा विपत्तो शरणं तव लक्ष्मणे निहतो भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानद्य शक्तिं प्रकटीं कुरु हेन लङ्केश्वरो वीर विजयस्तया दुर्निरीक्षोऽपि देवानी तद्बलं दर्शयादुनां ययालङ्कां प्रविश्य त्वं ज्ञातवान् स्वयं रावणान्तपुरत्युग्रे तानां बुद्धिं प्रकटीकुरु रुद्रावतारदत्तर्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमता यपटे श्रद्धयान्विता सर्वकष्टविनिर्मुक्तौ लभते वाञ्छितफलं गृहभूतार्दिते घोरेरणिराजभयत्त्वा त्रिवारं पठिनात् शीघ्रं नरमुच्चैतसङ्कटा